कः समूहः प्रथमं क्रीडिष्यति अस्य कृते आचार्य वर्यैः प्रोफेसर दिनेश कुमार गर्ग महोदयैः इदानीं निर्णयः विजेता संजातः सः विजित्य अपरस्य समूहस्य कृते प्रहाराय अवसरः प्रदत्तः अपरः यः समूहः चन्द्रमौली विद्यापाठशालः समूहः यः अस्ति सः प्रहाराय उद्यतः सम्यग्रूपेण धैर्यपूर्वकेण क्रीडां कुर्वन्तु क्रीडकाः इति सम्यग्रूपेण अयं क्रीडकः क्रीडां करोति भो सम्यग्रूपेण कार्यं अतीव शोभनं कार्यं कृतवान् सः मन्ये कश्चन व्यवधानः सञ्जातः तथापि तत्र विवादः सञ्जायते मन्ये सञ्चालकः तत्र गतः अस्ति उभयोः पक्षयोः सम्यक् रूपेण निर्णयः कृतः सञ्चालकेन इदमेव दायित्वं भवति यत् सः समूहेषु सामञ्जस्यं कथं भवेत् इति सर्वं सम्पादयति अयं सञ्चालकः आं सम्यक् रूपेण यः क्रीडां यः क्रीडकः क्रीडायां निरस्तः सञ्जातः सः बहिर्गत्वा दूरे उपविश सम्यक् रूपेण नारायणानन्दतीर्थ वेद विद्यालयतः समागतः यः समूहः विद्यते नारायणानन्दतीर्थवेदविद्यालयतः यः क्रीडकः आगतः अस्ति सः गत्वा स्वकीयां क्रीडां प्रदर्शयति पुनश्च अपरः समूहः स्वकीयं क्रीडकं प्रेषयति सः सम्पूर्णानन्दसंस्कृतविश्वविद्यालय समूहतः यः क्रीडकः क्रीडति सः स्वकीयं प्रयासं कृतवान् परञ्च सम्यक् रूपेण क्रीडकैः अयं क्रीडकः गृहीतः अतः तत्र लेखां न अस्पृशत् अतः सः निरस्तः सञ्जातः पुनः एकवारं वेदान्तिवेदविद्यापीठसमूहेन गतः यः क्रीडकः अस्ति सः क्रीडकः सम्यक् रूपेण क्रीडां क्रीडितवान् अतीव सम्यक् रूपेण हमारे दीक्षांत लान में जो है खेला गया और वो परंपरागत रूप से बच्चे जो है उसमें धोती पहनकर और अपने परंपरा में जो है उन्होंने उसको खेला संस्कृत में उसकी कमेंट्री की गई जिससे हमारे भारतीय संस्कृति में हमारा जो संस्कृत है वो आम जन की भाषा बन सके लोगों को जो है साधारण रूप से जो है संस्कृत का ज्ञान मिल सके।